तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्याम् उत्तरायणे ग्रीष्मऋतौ महामाङ्गल्य प्रथमासोत्तमे पुण्यपवित्रे शुभे विघ्नता परिसमाप्त्यर्थं महागणपतिस्मरणं च करिष्मुतते नमः जाते रुद्रशिवातनूरघोरापापकासिनी सन्तमया गिरिसन्ता विजाकसीः जामि भुङ्गिरिसन्तहस्ते विभर्गतवे शिवाङ्गिरिद्रताङ्कुरु माहि त्वाम्रीडत्वाम् गन्धर्वा आखानस्त्वामिन्द्रस्त्वाम् बृहस्पति जे नो अस्तु त्रियाज मा नमो बिल च नमो बर्मिणे च बरूथिने च नमः श्रुताय च श्रुतसेनाय देवता वरुणो देव कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि धीरस्तु उत्तरोत्तरवृद्धिरस्तु नोऽस्तु सत्या सन्तु यजमानस्य कामाः नमः पार्वतीपतये हर हर